नमः सर्वेभ्यः। अद्य शिक्षावर्गस्य एकादशः पाठः, आगस्ट् मासस्य अष्टादशः दिनाङ्कः। प्रार्थनया आरम्भं कुर्मः। गुरुरेव गतिर्गुरुमेव भजे, गुरुणैव सहास्मि नमो गुरवे। न गुरोः परमं शिशुरस्मि, गुरोर्मतिरस्ति गुरौ मम पाहि गुरो। गतवर्गे व्याकरणांशेषु चर्त्वसन्धेः उदाहरणानि ज्ञातानि, अभ्यासः अपि कृतः। कः नियमः, चर्त्वसन्धिः कदा भवति इति ज्ञातवन्तः। काव्यांशेषु भगवद्गीताश्लोकानाम् अध्ययनं कृतवन्तः, एवं प्रहेलिकाद्वयं ज्ञातवन्तः। राज्ञसम्बोधनं किं स्यात्, पूजायां किं पदं प्रोक्तम् इत्यादि। अद्य चर्त्वसन्धेः अभ्यासान् कृत्वा अभ्यासं कृत्वा अग्रे अन्यमेकं सन्धिं जानीमः। कः नियमः चर्त्वसन्धेः? यत्र वर्गस्य तृतीयः वर्णः जश् वर्णः भवति, तस्य कर्कषव्यञ्जनेषु परेषु। कर्कषव्यञ्जनं नाम प्रतिवर्गं प्रथमः द्वितीयः वर्णः। क ख च छ ट ठ त थ प फ श ष स, एतानि कर्कषव्यञ्जनानि इति उच्यन्ते। एतेषु परेषु जश् वर्गस्य तृतीयवर्णस्य स्थाने प्रथमवर्णः आदेशः भवति, तस्यैव वर्गस्य प्रथमः। क च ट त प इत्येते वर्णाः आदेशाः भवन्ति। एषः सन्धिः चर्त्वसन्धिः इति उच्यते। अभ्यासं पश्यामः। सन्धिं विभजत ये वक्तुमिच्छन्ति कृपया हस्तमुन्नयन्तु। नमस्ते महोदय, दिस् इस् षट् सत्पति, इट् इस् षड् प्लस् सत्पति, षड् प्लस् सप्तति, षट् सप्ततिः, षट् देन् उद् उत्पत्ति, दट् इस् उद् प्लस् पतति इज़ इक्वल टू उत्पतति, उत्पतति, उद् प्लस् पतति। ओके, थैंक यू, धन्यवादः। सो षट्सप्ततिः इति संख्या, सप्ततिः पञ्चाशत्, षष्टिः सप्ततिः सेवेन्टि, षट् सप्ततिः। उत्पतति बौन्स् इत्यर्थे अपि प्रयुज्यते, अथवा उड्डयते, आकाशे उड्डयते इत्यर्थे अपि उत्पतति इति प्रयोगः अस्ति। विमानम् उत्पतति, सो टेक्स् आफ् इत्यर्थे। महालक्ष्मी नमस्ते। ऋत्विक् प्रधानः, ऋत्विग् प्लस् प्रधानः, ऋत्विग् प्लस् प्रधानः, ऋत्विक् प्रधानः। पतत् पर्णं, पदद् पर्णं प्लस् पर्णं, पतद् प्लस् पर्णं, पतत् पर्णं। धन्यवादः। प्रधानः ऋत्विक्, ऋत्विक् यः यज्ञं कारयति सः ऋत्विक् इति उच्यते। तेषु प्रधानः मुख्यः ऋत्विक् प्रधानः। पतत् पर्णं तत्तु ज्ञायते एव, यत् पर्णं
पतत अस्ति तत पतत पर्णम स्वामिनाथम श्रूयते तद प्लस ते तद प्लस ते तत्ते इति एतद् प्लस् फलम् एतत् फलं तत् ते सर्वनामद्वयं प्रसङ्गं विना न ज्ञायते एतत् फलं सर्वैः ज्ञायते एव रामकृष्णराव महोदय महद् कार्यम् महत् कार्यम् महद् प्लस् कार्यम् कार्यम् महत् कार्यम् तस्माद् करोति तस्मात् करोति तस्माद् करोति तस्मात् करोति अर्थः ज्ञायेत अग्रिमः अभ्यासः सन्धिः कर्तव्यः यत्र विच्छेदः दत्तः तत्र सन्धिः कर्तव्यः वीरभद्रराव गुड् मार्निङ्ग् केन् यु हियर् मी श्रूयते वदतु भूभृद् प्लस् पतिः भूभृत् पतिः भूभृत् पतिः उद् प्लस् खननं उत्खननम् उत्खननं सम्यक् भूभृत् पतिः भूभृत् पर्वतः पर्वतानां पतिः राजा पर्वतराजः इत्यर्थः अथवा भूभृत् इत्यस्य राजा इत्यर्थः अपि अस्ति सो राज्ञां राजा सार्वभौमः इत्यर्थे अपि प्रयोक्तुं शक्यते उत्खननम् भूमौ किमपि निक्षिप्तं तस्य उत्खननं क्रियते यथा किमपि पुरातनं पुरातनकालस्य वस्तूनि निधिः इत्यादीनाम् उत्खननं क्रियते सीता नारायण नमस्ते भगिनि नमस्ते षट् कर्माणि षड् कर्माणि अस्ति षट् कर्माणि षट् कर्माणि तादृक्लिष्टं तादृक्लिष्टं सम्यक् षट् कर्माणि तादृक्लिष्टं तादृक् तावत् कष्टमस्ति इति वदामः तथा तादृक्लिष्टम् पद्मनाभनय्य नमस्ते अप्सु इति वस्तुतः पदस्य मध्ये सन्धिः अप्सु इति एकमेव पदम् अप्शब्दः जलम् इत्यर्थः नित्यं बहुवचनान्तः शब्दः आपः अपः अद्भिः इत्यादि तस्य सप्तमी बहुवचने अप्सु इति भवति जलम् इत्यर्थः जले इत्यर्थः भिषक्तुल्यः ककार आदेश भिषक्तुल्यः सो धन्यवादः भिषक् वैद्यः इत्यर्थः वैद्येन समानः चिकित्सादिकं यद्यपि वैद्यः न तथापि औषधं दातुम् अर्हति इत्यर्थे स्यात् अग्रे अन्ये केऽपि वक्तुमिच्छन्ति प्रश्नद्वयमस्ति तु शारदा गोपालन् न श्रूयते नमस्ते सुहृद् प्रेम सुहृत् प्रेम सुहृत् प्रेम
सुहृत् प्रेम युष्मात् समीपे युष्मत् समीपे सम्यक् सो सुहृत् प्रेम मित्राणां विषये प्रीतिः इत्यर्थः युष्मत् समीपे भवतां समीपे इति अयं चर्त्वसन्धिः यत्र वर्गतृतीयस्य वर्गप्रथमः आदेशः भवति कर्कषव्यञ्जने परे अग्रिमः अस्माभिः अधीयमानः सन्धिः अनुनासिकसन्धिः अनुनासिकसन्धिः आदौ कानिचन वाक्यानि पश्यामः तत्र उदाहरणानि जानीमः षण्मुखः शिवस्य पुत्रः अस्ति षण्मुखः षड् मुखः षण्मुखः सो षण्मुखः इत्यस्ति तत्र णकारः पूर्वं डकारः आसीत् तस्य स्थाने णकारः भवति षण्मुखः सर्पः त्वङ्मोचनं करोति त्वङ्मोचनं तत्र ङकारः पूर्वं गकारः आसीत् त्वग् मोचनं त्वङ्मोचनं त्वक् चर्म सो चर्मं मुञ्चति इत्यर्थः सो द मोल्टिङ्ग् गिविङ्ग् अप् आफ् इट् स्किन् इस् काल्ड् त्वङ्मोचनं सो यद् भवता उक्तं तन्न रोचते मह्यं तन्न तद् न इति स्थिते तन्न इति भवति जगन्नाथस्य मन्दिरं पुर्याम् अस्ति जगन्नाथः तत्र पूर्वं दकारः जगद्नाथः जगन्नाथः एतत् सर्वे जानन्ति जगन्नाथस्य मन्दिरं पुर्याम् अस्ति पुरीक्षेत्रे अस्ति इत्यर्थः दिङ्नागाः नाम दिग्गजाः दिङ्नागाः नकारः दिग्नागाः दिङ्नागाः दिग्गजाः एव दिङ्नागाः नागशब्दस्य गजः इत्यपि अर्थः अस्ति सर्पः इत्यपि अर्थः अस्ति अत्र तु गजः इत्यर्थे दिङ्नागाः अष्टदिग्गजाः सन्ति ते एव दिङ्नागाः इति उच्यन्ते बृहन्नगरम् एतत् सो बृहन्नगरं बृहद् नगरं बृहन्नगरम् अयम् अनुनासिकसन्धिः कः नियमः वर्गस्य तृतीयः भवति तस्य अनुनासिके परे अनुनासिकः नाम वर्गस्य पञ्चमे वर्णे परे ङ्ञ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 ्
तस्य स्थाने तस्यैव वर्गस्य पञ्चमः अनुनासिकः वर्णः आदेशः भवति स एव अनुनासिकसन्धिः इति उच्यते अत्र एतत् स्मारयामि अनुनासिकः भिन्नः अनुस्वारः भिन्नः ज्ञायते किल सो अनुस्वारः पृथक् वर्णः सो द डाट् आन् द टाप् उपरि या बिन्दुः क्रियते सः अनुस्वारः इत्युच्यते अनुनासिकः तु भिन्नः ओके सो अनुनासिकवर्णाः स्वरेषु अपि भवन्ति व्यञ्जनेषु अपि भवन्ति व्यञ्जनेषु एतानि पञ्चव्यञ्जनानि ङ ञ ण न म सो एतानि व्यञ्जनानि नित्य अनुनासिकानि इति उच्यन्ते सो दे आर् कम्पल्सरिलि नेसल् सर्वदा अनुनासिकानि एव अन्यानि
य व ल एतानि त्रीणि व्यञ्जनानि अनुनासिकानि अपि भवन्ति निरनुनासिकानि अपि भवन्ति सो सामान्यतः य व ल इति भवति यदा अनुनासिकः भवति तदा तस्य सूचनार्थम् एषः वर्णः अनुनासिकः अस्ति इति बोधयितुम् उपरि चिह्नं क्रियते एषः चिह्नः चन्द्रबिन्दुः इति उच्यते सो चन्द्रबिन्दुः अनुनासिकं सूचयति केवलबिन्दुः अनुस्वारं सूचयति यत्र य व ल इति अनुनासिक यकार वकार लकाराः सो ङ्ञ एतेषां चन्द्रबिन्दुः नापेक्षते यतोहि एते सर्वदा अनुनासिकाः सो य व ल अनुनासिकः अस्ति चेत् चन्द्रबिन्दुः क्रियते नो चेत् चन्द्रबिन्दुः न क्रियते एवमेव अ इति अस्ति स्वराः अपि भवन्ति स्वराः अपि केवलस्वराः भवन्ति अनुनासिकाः स्वराः भवन्ति अ इति यदि अनुनासिकः तदा चन्द्रबिन्दुः क्रियते नो चेत् केवलम् अ स्वरैः अपि चन्द्रबिन्दुः भवति अ ई यत्र स्वरः अनुनासिकः इति कर्तुम् इष्यते तत्र स्वराणाम् उपरि अपि चन्द्रबिन्दुः भवति यत्र यवलाः अनुनासिकाः तत्र चन्द्रबिन्दुः क्रियते सर्वत्र यत्र यत्र एवं वक्ररेखां कृत्वा बिन्दुं स्थापयामः चन्द्रबिन्दुः इति कथ्यते तत्र अयं वर्णः अनुनासिकः नासिकायाः साहाय्येन उच्चारणं करणीयम् इत्यर्थः अनुस्वारः तु पृथग् वर्णः ओके सो देर् आर् नो वेरैटीस् इन् अनुस्वार स्पष्टम् अवगतम् इति भावयामि यतोहि पुनः पुनः पृच्छन्ति अनेन व्याजेन वदामि इति चिन्तितं रेफस्य अनुनासिकः न भवति वा इति चेत् न भवति रेफस्य अनुनासिकः भेदः नास्ति य वा न तेषामेव अस्ति सो चन्द्रबिन्दुः अनुनासिकः केवलबिन्दुः अनुस्वारः चन्द्रबिन्दुं विना अपि अनुनासिकानि भवन्ति ङ ञ ण न म एतानि अनुनासिकानि केऽपि प्रश्नाः सन्ति वा अत्र अर्थे भेदः भवति वा इति चेत् न भवति अयं तु केवलं वर्णस्य उच्चारणे एव भेदः अर्थभेदः नास्ति केवलम् इत्युक्ते अनुनासिकः वा अननुनासिकः वा तेन अर्थभेदः न भवति इट्स् अ प्यूर्लि फोनेटिक् थिङ्ग् नाट् अ सेमेण्टिक् थिङ्ग् ए ओ एतेषामपि अनुनासिकः भवति वा सर्वेषां स्वराणां भवति सर्वेषां स्वराणाम् अनुनासिकप्रभेदः अस्ति ए ओ ऐङ् औ सर्वेषां स्वराणाम् अनुनासिकप्रभेदः भवितुम् अर्हति यदि प्रयोगः अस्ति एषु दिनेषु उच्चारणे स्वरेषु अनुनासिकः अननुनासिकः इत्यस्य भेदः न क्रियते अस्माभिः पाणिनेः व्याकरणे अस्ति कुत्र स्वराः अनुनासिकाः भवन्ति इत्यादि वेदेषु उच्चारणे भेदः भवति लौकिकसंस्कृते स्वराणाम् उच्चारणे अनुनासिकस्य उपयोगः अस्माभिः न क्रियते उदाहरणम् इति किमपि न अस्माभिः न क्रियते लौकिकसंस्कृते स्वराणाम् अनुनासिकत्वं नास्ति यत्र कुत्रापि लेखितुं शक्नुमः तावदेव व्याकरणे अस्ति व्याकरणशास्त्रे कदाचित् भवति वेदेषु उच्चारणस्य भेदः भवति
व्यञ्जनेषु अनुनासिकाः तु अस्माभिः उपयुज्यन्ते. ङान्याना नाम एवं संयोगः, संलापः, संवादः इत्यादिषु अनुनासिकानां व्यञ्जनानाम् उपयोगः अस्माभिः क्रियते, अनुनासिकानां स्वराणाम् उपयोगः न क्रियते. अस्तु अग्रे गच्छामः. अनुनासिकसन्धिः वर्गतृतीयस्य स्थाने वर्गपञ्चमः. एतत् सर्वदा स्मर्तव्यं. चर्त्वसन्धिः अस्ति, जष्ट्वसन्धिः अस्ति, अनुनासिकसन्धिः अस्ति. ओके, सो बहु समानरीत्या भवति. यत्र वर्गस्य प्रथमः वर्णः आदेशः भवति सः चर्त्वसन्धिः. यत्र वर्गस्य तृतीयः वर्णः आदेशः भवति सः जष्ट्वसन्धिः. यत्र वर्गस्य पञ्चमः वर्णः आदेशः भवति सः अनुनासिकसन्धिः. चर्त्वसन्धिः कुत्र भवति? यदा अग्रे विद्यमानः वर्णः कर्कषव्यञ्जनं भवति तदा प्रथमवर्णः चर्त्वं भवति, प्रथमवर्णः आदेशः. सो अग्रे विद्यमानः वर्णः मृदुव्यञ्जनं भवति चेत् अथवा स्वरः भवति चेत् तृतीयः वर्णः भवति, सः जष्ट्वसन्धिः. अग्रे विद्यमानः अनुनासिकवर्णः भवति चेत् पञ्चमः वर्णः आदेशः भवति, सः अनुनासिकसन्धिः. इदानीम् एतत् स्मर्तव्यम्, अत्र वर्गपञ्चमः यः अस्ति एषः अनुनासिकसन्धेः नियमः. वस्तुतः व्याकरणशास्त्रे कथमस्ति, कस्यापि वर्गीयव्यञ्जनस्य अनुनासिके परे अनुनासिकः आदेशः इत्येव उच्यते. किन्तु सामान्यतः किं भवति, आदौ जष्ट्वसन्धिः भवति. जष्ट्वसन्धिः यतोहि एतानि अपि मृदुव्यञ्जनानि किल, अतः अन्यः कोऽपि वर्णः अस्ति चेत् आदौ जष्ट्वसन्धिः भवति, अनन्तरम् अनुनासिकसन्धिः भवति. उदाहरणं जगत् इति शब्दः अस्ति, जगत् प्लस् नाथः, अत्र नकारः मृदुव्यञ्जनम्, अतः आदौ जष्ट्वसन्धिः भवति, जगद्नाथः इति भवति. जष्ट्वसन्धेः अनन्तरम् अनुनासिकसन्धिः भवति, जगन्नाथः इति. सो पाणिनीयव्याकरणरीत्या इयमेव प्रक्रिया. सो अत्र मया वर्गस्य तृतीयस्य स्थाने वर्गपञ्चमः इति उक्तं. सो दिस् इस् एन् इफेक्टिव् रूल्. द एक्चुअल् रूल् फार् अनुनासिकसन्धि डस् नाट् स्पेसिफै दट् इट् हेस् टु बि वर्गस्य तृतीयः. यत्किमपि वर्गीयव्यञ्जनं भवति चेत् अनुनासिकसन्धिः भवति, किन्तु अन्यः कोऽपि वर्णः अस्ति चेत् सर्वदा आदौ जष्ट्वं भवति. जष्ट्वं भवति चेत् वर्गस्य तृतीयः भवति, अनन्तरं तस्य स्थाने वर्गस्य पञ्चमः भवति. सो जगत् नाथः, सो आदौ जष्ट्वं भवति, जगद् नाथः, अनन्तरम् अनुनासिकसन्धिः भवति, जगन्नाथः. इदानीं जगन्नाथः इत्यस्य सन्धिविच्छेदः कर्तव्यः चेत् जगद्नाथः इत्यपि वक्तुं शक्यते, जगत् नाथः इत्यपि वक्तुं शक्यते. सो बोत् आर् एक्सेप्टेड्. अस्मिन् स्तरे यदा प्राथमिकस्तरे पठ्यते तदा जगत् नाथः जगन्नाथः इति वक्तुमपि शक्यते. वस्तुतः शिक्षापुस्तके तथैव अस्ति, शिक्षावर्गस्य पाठ्यपुस्तकेषु तथैव अस्ति. जगन्नाथः इत्यस्य छेदः जगत् नाथः इति भवति, तदपि युक्तं. किन्तु पठनस्तरे एव सम्यक् जानीमः चेत् अग्रे इतोपि सम्यक् व्याकरणं
अध्येतुं शक्यते इत्यतः मया एवं प्रदर्श्यते, नो चेत् मनसि भ्रमः भवति, जगत् नाथः इत्यस्ति, तत्र किं कर्तव्यं, जष्ट्वं कर्तव्यं वा, अनुनासिकः कर्तव्यः वा इति भवति, यतोहि जगद्गुरुः, जगत् गुरुः इत्यस्ति चेत् जष्ट्वम् इति वदामः, मृदुव्यञ्जनं, तर्हि अत्र किमर्थं जष्ट्वं न भवति इति प्रश्नः भवति, जष्ट्वं भवति अनन्तरम् अनुनासिकः भवति, अतः मया स्पष्टं प्रदर्श्यते परीक्षादृष्ट्या लेखने उभयं लेखितुं शक्यम्, उभयं लेखितुम् अर्हन्ति, उभयं युक्तं, प्रक्रिया कथं भवति इति ज्ञातव्यं, सो जगन्नाथः जगत् नाथः एव, किन्तु आदौ जष्ट्वेन तकारस्य दकारः, ततः दकारस्य नकारः, एवमेव तत्र गीतायां प्रसिद्धः श्लोकः अस्ति, मन्मनाभव मद्भक्तो मद्याजी मां नमस्कुरु, सर्वत्र मत् इत्यस्ति, मम इत्यर्थः, सो मद्भक्तः, मत् भक्तः, मद्भक्तः जष्ट्वं, मद्याजी, मत् याजी मद्याजी, एवमेव मन्मनाः इत्यत्र मत् मनाः, आदौ मद् मनाः जष्ट्वं भवति, ततः मन्मनाः अनुनासिकसन्धिः भवति, मन्मनाः एषः अनुनासिकसन्धेः नियमः। इतोपि एकः अंशः अस्ति, आदौ किञ्चित् अभ्यासं कृत्वा अनन्तरं तम् अंशं पश्यामि। केऽपि प्रश्नाः सन्ति वा एतावता? पश्यामः तर्हि, अभ्यासं कुर्मः, सन्धिः योजनीयः, ये वक्तुमिच्छन्ति कृपया हस्तम् उन्नयन्तु। निर्मला राजशेखर, यू हैव टू अनम्यूट योरसेल्फ। वाङ्नियमः प्रथमः प्रथमः वाङ्नियमः सम्यक्। मद्निवास मन्निवास चतुर्थं मन्निवासः चतुर्थम् विद्युत् नगरी विद्युत् नगरी विद्युन्नगरी पुनः चतुर्थं सम्यक्, धन्यवादः। विद्युन्नगरी रामानुजन् नमस्ते। तस्माद् नागरिकः, तस्मान् नागरिकः, द सेकेण्ड् वन्, तद् मङ्गलं, तन् मङ्गलं, द थर्ड् वन्, शोभा नमस्ते। एतद् प्लस् मध्ये, एतन् मध्ये द्वितीयम्, एतन्मध्ये जगद् प्लस् नाथः, जगन्नाथः तृतीयम्। साम्राड् मनसि, साम्राण् मनसि प्रथमम्, प्रथमं, धन्यवादः। सम्राण् मनसि उषा नमस्ते, श्रूयते वा? श्रूयते, वदतु। षड् मुखः, षण्मुखः द्वितीया, त्वग् मोचनं,
त्वं मोचनं प्रथम. धन्यवादः. धन्यवादः. वीरभद्रा. Yeah, I was trying to show. प्रश्नः अस्ति वा? तन्नयनं तत् नयनम् आर् तद् नयनं नम्बर् वन् जगन्नियामकः जगद् प्लस् नियामकः नम्बर् फोर्. धन्यवादः. वरुण विश्वनाथन्. श्रूयते वा? अस्तु. मधुलन् नमसि मधुलन् नमति मधुलिड् नमति द्वितीयं. सम्यक्. मधुलिड् नमति. यन् मण्डलं यद् मण्डलं तृतीयं. सम्यक्. धन्यवादः. यद् मण्डलम् रामकृष्णराव् महोदय. सकृद् सकृद् नष्टं द्वितीयं. द्वितीयं सकृद् नष्टं. सकृद् एकवारम् इत्यर्थः. षट् मासा षण्मासः प्रथमं अल्ल इदु फोर्त् वन्. षड् प्लस् मासः षण्मासः. सम्यक्. धन्यवादः. षड् मासाः षण्मासाः. स्वामिनाथन्. रान् मन्दिरं रान् रास् मन्दिरं तृतीय. विच् वन्? अत्र नकारः अस्ति. तृतीयं राड् मन्दिरं. राड् इत्युक्ते राजा इत्यर्थः. राज्ञः मन्दिरं. विषन् मित्रं विषक् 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 प्लस् मित्रं द्वितीयं. द्वितीयं भिषक् मित्रं. सम्यक्. भिषङ् मित्रं. महालक्ष्मी. जाग्रन् नागरिकः जाग्रद् सेकेण्ड् वन् द्वितीयं. सोरि जाग्रद् नागरिकः फस्ट् वन् जाग्रत् नागरिकः. यथा मया उक्तम् उभयथापि लिख्यते. अतः एव अत्र आदौ जष्ट्वं भवति अनन्तरम् अनुनासिकः. जाग्रन् नागरिकः. सो अन् अवेर् सिटिज़न् केर्फुल् जाग्रति जागर्तीयः नागरिकः सः. दिङ् मध्ये दिग् मध्ये फस्ट् वन्. दिग् मध्ये दिङ् मध्ये. सम्यक्. धन्यवादः. मधुलिड् नमति कः अर्थः इति केनचित् पृष्टं. मधुलिड् मधुलिड् भ्रमरः इत्यर्थः अस्ति. अथवा यः मधु लेढि मधु लेढि लेढि लिक्स् इत्यर्थः. सः मधुलिट् इत्युच्यते. भ्रमरः इत्यर्थे प्रयोगः भवति सामान्यतः. अग्रे वाक्येषु प्रयोगः प्रदर्शितः. तत्र सन्धिच्छेदः कर्तव्यः. केऽपि वक्तुमिच्छन्ति? अविनाश वैद्य. तन्नक्षत्रं
बहु दूरे विद्यते तद् नक्षत्रं तद् सेकंड वन तद् नक्षत्रं तन्नक्षत्रं बहु दूरे विद्यते वृक्षे षण् नारिकेलफलानि सन्ति षड् षड् षट् नारिकेलं थर्ड् वन् फस्ट् इट् विल् बिकम् जस्ट् वन्दि इट् विल् बिकम् षड् नारिकल् अण्ड् देन् इट् विल् बिकम् षण् नारिकेल फलानि सम्यक् षण् नारिकेलफलानि धन्यवादः पद्मनाभन् पर्वतात् नद्यः प्रवहन्ति पर्वतात् गोष्ठ पर्वतात् पर्वतात् नद्यः आदौ जष्ट्वं ततः अनुनासिकः रान् महीम् राट् टु राड् महीम् सो राट् महीम् राड् महीम् राजा भूमिं पालयति इत्यर्थः ऋत्विग् ऋत्विग् मन्त्रान् ऋत्विग् टु ऋद्विन् ऋत्विग् मन्त्रान् सो ऋत्विग् मन्त्रं सम्यक् धन्यवादः शारदा माता श्रूयते मद् नाथः मद् निवासः मन् निवासः अत्र श्री श्री जगन् जगद् नाथः श्री जगद् नाथः तर्ड् वन् सम्यक् धन्यवादः सो मन्नाथः श्रीजगन्नाथः मद्गुरुः श्रीजगद्गुरुः मन्निवासस्तु वैकुण्ठः इति सर्वत्र भावयेत् इति चिन्तनीयं यः मम नाथः सः एव जगन्नाथः विष्णुः मद्गुरुः जगद्गुरुः मन्निवासः वैकुण्ठः यत्र वसामि स एव वैकुण्ठः इति भावना भवेत् सम्यक् इदानीम् अनुनासिकसन्धेः उदाहरणानि ज्ञातानि ऋत्विग् इत्यस्य कः अर्थः यः यज्ञं कारयति सः ऋत्विक् इत्युच्यते यज्ञे याजकः सो अनुनासिकसन्धिः सामान्यतः विकल्पः इट् इस् अन् आप्शनल् सन्धि प्रत्यये परे नित्यः अन्यत्र विकल्पः इति नियमः यथा चिन्मयः इत्यस्ति प्रसिद्धः शब्दः तत्र चिद् मयः चिन्मयः मयट् इति प्रत्ययः तत्र अस्ति सो यत्र यत्र मय इति आगच्छति हिरण्मय चिन्मय इत्यादि तत्र सर्वत्र मयट् इति प्रत्ययः तद्रूपम् इत्युक्ते सम्पूर्णमपि चिदेव अन्यत् किमपि नास्ति इत्यर्थे चिन्मयशब्दः सः प्रत्ययः सो प्रत्यये चिन्मयः इत्येव रूपं सन्धिः नित्यं भवति तद् मात्रं तत्रापि मात्रच् इति प्रत्ययः अस्ति तन्मात्रं पञ्चतन्मात्राणि इति उच्यन्ते पञ्चभूतानि तथा पञ्चतन्मात्राणि इति तत्र मात्रच् इति प्रत्ययः सो यत्र यत्र प्रत्ययः भवति तत्र अनुनासिकसन्धिः नित्यः किन्तु अन्यत्र सर्वत्रापि विकल्पः सन्धिः सो तद् मम इत्यस्ति चेत् तन्मम सन्धिः क्रियते चेत् तन्मम इति भवति नो चेत् केवलं तद् मम इत्यपि वक्तुं शक्यते सो वाक् मूलं यदि अनुनासिकसन्धिः भवति तर्हि वाङ्मूलं न भवति चेत् वाग्मूलम् उभयं शुद्धं न अनुनासिकसन्धिः न भवति चेत् वर्गस्य तृतीयः वर्णः एव भवति एतत्तु सर्वत्र सत्यं यथा वस्तुतः नियमानुगुणं
षड् मुखः इत्युक्ते षण्मुखः षड्मुखः इति उभयथा भवेत् किन्तु प्रयोगम् आश्रित्य एव व्यवहारः कर्तव्यः कोऽपि षड्मुखः इति न वदति षण्मुखः इत्येव प्रसिद्धं विशिष्य यत्र कस्यचित् नाम भवति अथवा बहु प्रसिद्धः शब्दः जगन्नाथः कोऽपि जगद्नाथः इति न वदति सत्यमेव व्याकरणरीत्या तत्र जगद्नाथः षड्मुखः इत्यादि भवति किन्तु प्रयोगे षण्मुखः जगन्नाथः इत्येव प्रसिद्धं तदपि स्मर्तव्यं व्याकरण शास्त्रदृष्ट्या पूर्वं यद्यद् दृष्टवन्तः सर्वत्रापि अनुनासिकसन्धिः विकल्पेन भवति कर्तुं शक्यते अथवा तद्विना केवलं तृतीयः वर्णः अपि भवितुम् अर्हति किन्तु दृष्ट्वा प्रयोगः कर्तव्यः सामान्यतः तद् शब्दः एतद् शब्दः अस्ति चेत् शक्यते उभयतः अपि एतद् नास्ति एतन्नास्ति इति सन्धिः तु ज्ञातव्यः यथा प्रयोगः अस्ति तथा कर्तव्यम् अत्र एकः प्रश्नः अस्ति प्रत्ययः नाम कः इति तस्य कथनं क्लेशः एव यतोहि व्याकरणशास्त्रे प्रत्ययः इति सम्यक् सो इट् इस् अ टेक्निकल् टर्म् सप्तविधाः प्रत्ययाः सन्ति सुप् प्रत्ययाः ज्ञायन्ते इति भावयामि सो रामः रामौ रामाः इत्यादि यत्र भवति सः सुप् प्रत्ययः इति तिङ् प्रत्ययाः पठति पठतः पठन्ति इत्यादिषु विकरणप्रत्ययाः अपि तत्र मध्ये भवन्ति पठ् अति नृत् यति नृत्यति पठति इत्यादिषु मध्ये अ य क्रीणाति ना इति ये प्रत्ययाः ते विकरणप्रत्ययाः इति उच्यन्ते कृत् प्रत्ययाः सन्ति ज्ञायन्ते कृतवान् कर्तुं कृत्वा इत्यादि तद्धितप्रत्ययाः सन्ति दशरथस्य पत्यं दाशरथिः बुद्धिः अस्य अस्ति इति बुद्धिमान् सो अपत्यार्थे अथवा मतुप्रत्ययः इत्यादि अनन्तरं स्त्रीप्रत्ययाः सन्ति सो अजः अजा गौरः गौरी इत्यादि स्त्रीप्रत्ययाः सन्ति सनादिप्रत्ययाः सन्ति कर्तुम् इच्छति तस्य चिकीर्षा चिकीर्षति इत्यादिषु सनादिप्रत्ययाः तेषाम् एक्सास्टिव् लिस्ट् ज्ञातुं कष्टं यतोहि तद्धितप्रत्ययाः एव प्रायः पञ्चशतं ददात् अबौट् 500 तद्धितप्रत्ययास् मोर् देन् 120 कृत् प्रत्ययास् अन्यप्रत्ययाः न्यूनाः किन्तु कृत् प्रत्ययाः तद्धितप्रत्ययाः बहु अधिकाः अतः के प्रत्ययाः इति तथा सरलतया ज्ञातुं न शक्यते अत एव मया स्पष्टम् उक्तं प्रसङ्गमाश्रित्य ज्ञातव्यं सो अत्र अनुनासिकसन्धौ प्रायः एतत् प्रत्ययद्वयं भवति मया मात्र कदाचित् मतुप् प्रत्ययः भवेत् अन्यप्रत्ययाः न सन्ति सो अनुनासिकसन्धिः ज्ञातः इति भावयामि अग्रे गच्छामः अनुनासिकसन्धेः अभ्यासाः दीयन्ते इदानीं काव्यांशेषु भगवद्गीता श्लोकानाम् अध्ययनं कुर्मः सो अर्जुनः स्वजनान् दृष्ट्वा खिन्नः कृष्णं प्रति कथयति दृष्ट्वे मम स्वजनं कृष्ण युयुत्सुं समुपस्थितं सीदन्ति मम गात्राणि मुखञ्च परिशुष्यति इत्यादि आरभ्य कथयति ये वक्तुमिच्छन्ति ते हस्तमुन्नयन्तु सामान्यतः केचन प्रयत्नं कुर्वन्ति अन्येपि कुर्युः इति मम इच्छा दोषाः भवेयुः क्लेशः नास्ति प्रारम्भिकस्तरे यदा श्लोकानाम् अन्वयरचनायां प्रयत्नः क्रियते तदा कदाचित् दोषाः
भवन्ति किन्तु प्रयत्नः न क्रियते चेत् कदापि कौशलं न प्राप्यते दोषैः संस्कृते विशिष्य तदेव आदौ उच्यते संस्कृतभारत्याः सम्भाषणशिबिरं गच्छामः चेत् भीतिं विना सम्भाषणं कुर्वन्तु शुद्धं वा अशुद्धं वा क्लेशः नास्ति यतोहि प्रयत्नः न क्रियते चेत् ज्ञानं न लभ्यते अतः सर्वेपि एकस्य श्लोकस्य वा गृहे पूर्वमेव अभ्यासं कर्तुं सप्ताहस्य समयः तु लभ्यते किल एकस्य श्लोकस्य वदामि एका घण्टा अपेक्षते कदाचित् घण्टाद्वयमपि अपेक्ष्यते अवगच्छामि यतोहि तथा सरलतया न भवति शब्दकोशः द्रष्टव्यः शब्दरूपं धातुरूपं किन्तु तेनैव महान् लाभः भवति ज्ञानं बहु सम्यक् वर्धते अस्तु इदानीं ये वक्तुम् इच्छन्ति अग्रिमसप्ताहे वा अन्येपि प्रयत्नं कुर्युः इति मम इच्छा इदानीं येपि सिद्धाः चेत् कृपया हस्तम् उन्नयन्तु नमस्ते भगिनि पदविभागः सन्धिः च न काङ्क्षे विजयं कृष्ण न च राज्यम् अनुस्वारसन्धिः सुखानि च किं पुनः अनुस्वारसन्धिः नः विसर्गसन्धिः राज्येन गोविन्द किं भोग किम् अनुस्वारसन्धिः भोगैः विसर्गसन्धिः जीवतेन वा सम्यक् सामान्यतः ऐ डिडन्ट् राइट एनीथिंग वाक्यविश्लेषणं क्रियापदं न काङ्क्षे प्रथमाविभक्ति अहं किं सम्बोधनप्रथमा हे कृष्ण गोविन्द द्वितीया विभक्ति विजयं राज्यं सुखानि तृतीया विभक्ति राज्येन भोगैः जीवितेन अव्ययं न च वा आकाङ्क्षक्रमेण अन्वयरचना नः किं नो राज्येन अहं न जानामि अस्मभ्यं वा आवां वा अस्माभिः वा अस्माकं वा अस्मभ्यं वा चतुर्थी वा षष्ठी वा इति उभयथापि वक्तुं शक्यते अत्र क्लेशः नास्ति अस्तु आकाङ्क्षक्रमेण अन्वयरचना नकाङ्क्षे न इच्छामि कः नकाङ्क्षे अहं नकाङ्क्षे अर्जुनः कानि नकाङ्क्षे विजयं राज्यं सुखानि च नकाङ्क्षे केभ्यः किं प्रयोजनम् किं प्रयोजनम् अस्ति इति अध्याहर्तव्यं यत्र किम् अस्ति किं सिध्यति इत्यादि अध्याहारः कर्तव्यः द्वितीयवाक्ये क्रियापदं नास्ति किं सिध्यति किं प्रयोजनम् इत्यादि अध्याहारः कर्तव्यः नः अस्मभ्यं किं प्रयोजनम् अहं न किञ्चित् डौट् अस्ति शङ्कम् अस्ति किं वा ऐ थिङ्क् ऐ not sure if kim is the right thing to add na tatra kim siddhyati athava kim prayojanam asti itteva kim prashnah swikartavyah kriya padam tadeva kim siddhyati
इत्युक्ते न सिद्ध्यति किं सिद्ध्यति इत्यस्य अत्र कः अर्थः सो इन् दिस् काण्टेक्स्ट् सो किं प्रयोजनम् इत्युक्ते प्रयोजनं नास्ति अथवा किमपि न सिद्ध्यति इत्येव क्रिया केन प्रयोजनं नास्ति अथवा केन किमपि न सिद्ध्यति राज्येन किमपि न सिद्ध्यति भोगैः किमपि न सिद्ध्यति जीवितेन किमपि न सिद्ध्यति तथैव अन्वयः वक्तव्यः साक्षात् अन्वयः कष्टं यतोहि क्रियापदं नास्ति सो सः राज्येन किम् इति पृच्छति चेत् कः अर्थः राज्येन किमपि प्रयोजनं नास्ति इत्यर्थः अतः तथैव अन्वयः वक्तुं शक्यते अस्तु सो कैः किं प्रयोजनं राज्येन भोगैः जीवितेन वा प्रयोजनं नास्ति किं प्रयोजनं सम्यक् अन्वयः हे कृष्ण अहं विजयं राज्यं सुखानि च न काङ्क्षे हे गोविन्द अस्मभ्यं राज्येन राज्येन भोगैः जीवितेन किं प्रयोजनम् अस्ति किं प्रयोजनम् अस्ति सम्यक् तात्पर्यार्थः हे माधव अहं सन्तोषं जयं राज्यम् अहं किम् अत्र पदं न जानामि देशं भूमिं जयं देशं सन्तोषं च अहं न इच्छामि हे गोपाल वयं देशेन सुखैः प्राणेन किं किं तात्पर्य प्रयोजनम् अत्र पदम् अस्माकं देशेन सुखैः प्राणैः वा किं प्रयोजनम् अस्ति अस्तु किं प्रयोजनम् अस्ति अर्थः सम्यक् उत्तमं सम्यक् प्रयत्नः कृतः व्याकरणांशः न काङ्क्षे काङ्क्षे इत्युक्ते आत्मनेपदे आत्मनेपद इति आत्मनेपद लट्लकार अहं किं दातु अहं न जानामि अहं चिन्तयामि काङ्क्ष दातु अस्तु मध्यम उत्तमपुरुषः एकवचनं विजयं राज्यम् अकारान्त पुल्लिङ्गः द्वितीया विभक्ति एकवचनं तत्र विजयः इति पुल्लिङ्गः राज्यम् इति नपुंसकलिङ्गः राज्यं नपुंसकलिङ्ग अस्तु अकारान्त नपुंसकलिङ्ग द्वितीया विभक्ति सुखानि अकारान्त नपुंसकलिङ्ग बहुवचनं द्वितीया विभक्तिः बहुवचनं द्वितीया विभक्ति अस्ति न च वा इति अव्ययानि किं किं शब्द एकवचनं किं शब्दः मकारान्त किं शब्दः नपुंसकलिङ्गः अहं कः विभक्ति चिन्तयामि प्रथमा अस्तु प्रथमा किं जानामि प्रथमा द्वितीया वा तदेव तत्र का क्रिया इति यदि किम् अस्ति किं सिद्ध्यति किं प्रयोजनम् इत्यादिवत् किं प्रयोजनम् अस्ति प्रयोजनम् अस्ति तत्र प्रयोजनम् इति प्रथम सो किं प्रयोजनं तत्र प्रथम किं जानामि किं करोमि इत्यादि वदामः चेत् तत्र द्वितीया भवति अस्तु धन्यवादः नः दकारान्त पुंलिङ्गः दकारान्त त्रिलिङ्गकः अहं चिन्तयामि चतुर्थी विभक्ति
तत्र युज्यते इट् मैट् बि बेटर् टु मेक् ए षष्ठी अस्माकं किं प्रयोजनम् इत्येव प्रश्नः भवति चतुर्थी विभक्तिः कथञ्चित् साधयितुं शक्यते बट् षष्ठी इस् मोर् नेचुरल् सो अस्माकं राज्येन किं भोगैः किम् इत्यादि सो नः इति उभयमस्ति चतुर्थी अस्मभ्यं नः अस्माकं नः अस्तु षष्टिविभक्ति बहुवचनं राज्येन जीवितेन अकारान्त राज्यम् इति नपुंसकलिङ्ग वा जीवितम् अपि नपुंसकलिङ्गम् अस्तु राज्येन जीवितेन नपुंसकलिङ्ग एकवचनं तृतीयविभक्ति भोगैः इति अकारान्तपुल्लिङ्गः तृतीयविभक्ति बहुवचनं कृष्णगोविन्द कृष्णगोविन्द इति अकारान्तपुल्लिङ्गः सम्बोधनप्रथम एकवचनं सम्यक् बहु उत्तमम् उत्तमः धन्यवादः बहु सम्यक् उक्तं सो सामान्यतः एषः अंशः अन्वये सम्बोधनपदं प्रथमं भवति सो हे कृष्ण हे माधव न काङ्क्षे न इच्छामि किं न इच्छामि विजयं जयं न इच्छामि राज्यं देशम् अथवा भूमिं न इच्छामि सुखानि भोगान् अथवा सन्तोषदायकानि वस्तूनि न इच्छामि इति एकं वाक्यं सो द्वितीयवाक्ये अध्याहारः कर्तव्यः सो किम् इत्यस्ति सो किं प्रयोजनम् अस्ति अथवा किं सिद्ध्यति इति अध्याहारः क्रियायाः अध्याहारः कर्तव्यः सो किं सिद्ध्यति इत्यस्य कः अर्थः किमपि न सिद्ध्यति इत्यर्थः सो केषां किमपि न सिद्ध्यति नः अस्माकं किमपि न सिद्ध्यति केन किमपि न सिद्ध्यति राज्येन इत्युक्ते भूमेः आधिपत्येन भोगैः सुखैः जीवितेन प्राणैः वा किमपि न सिद्ध्यति इति अन्वयः तत्र सिद्ध्यति इति क्रियापदस्य अध्याहारः क्रियते चेत् तत्र राज्येन भोगैः जीवितेन इति करणं भवति सो केनचित् पृष्टम् अत्र तृतीयायाः कः अर्थः इति करणम् इट् इस् द इन्स्ट्रुमेण्ट् टु संथिङ्ग् हेपनिङ्ग् सो राज्येन किमपि भवति किं भवति सन्तोषः भवति सुखं भवति इत्यादि किन्तु अर्जुनः वदति राज्येन किमपि न भवति सो अयं वस्तुतः अत्र प्रश्नः राज्येन किं भवति इति अर्जुनः प्रश्नं करोति किन्तु प्रश्नस्य कः अर्थः किमपि न भवति सो वाट् आफ् अयम् एतादृशः प्रयोगः सर्वासु भाषासु भवति राज्यमस्ति चेत् किं सो वाट् इफ् ऐ हेव् एव्रिथिङ्ग् इट् इम्प्लैस् दट् इट् डस् नाट् मीन् एनिथिङ्ग् सो अत्र किम् इति प्रश्नस्य न भवति इति तात्पर्यार्थः सो सो नः इति अत्र अस्माकम् इत्यर्थे सो नः हियर् डस् नाट् मीन् न सो न मीन्स् नो नः अस्माकं सो अस्मद्शब्दस्य षष्ठीविभक्तौ मम मे आवयोः नौ अस्माकं नः रूपद्वयं भवति सो राज्येन भोगैः जीवितेन वा अस्माकं किम् इत्युक्ते अस्माकं किमपि न सिद्ध्यति प्रयोजनं नास्ति इत्यर्थः सो नः इत्यस्य कः अर्थः इति केनचित् पृष्टं तदेव उक्तं चतुर्थीविभक्तौ अपि अस्ति अस्मभ्यं नः षष्ठीविभक्तौ अपि भवति अत्र प्रायः षष्ठ्यर्थः युक्ततरः स्यात् सो काङ्क्षे इति आत्मनेपदी धातुः वा इति पृष्टम् आम् सो काङ्क्षते आत्मनेपदी धातुः सो अत्र आत्मनेपदप्रयोगः काङ्क्षे इति
आत्मनेपदे उत्तमपुरुषे एकवचनरूपम्. अग्रे गच्छामः. सो अर्थः अवगतः, व्याकरणांशाः अपि ज्ञाताः इति भावयामः. अग्रे गच्छामः. अग्रिमश्लोकः. येषामर्थे काङ्क्षितं नो राज्यं भोगास्सुखानि च तैमेव स्थिता युद्धे प्राणां त्यक्त्वा धनानि च. सदगोपन् महोदय. You are saying something? Yesham, you want me to? Hastaha unnitaha asi ataha. Yadi vaktum arhati. No, I think I will not. I'm a little scared of this. Bhiti kim arthaha. Bhitya kim siddhyati iti adhya turmaha. Kim api na siddhyati itteva tatpariyam. अस्तु, अन्य केऽपि वक्तुम् इच्छन्ति? राज आचार्य. Can you hear me? श्रूयते. गुड् मार्निङ्ग् मेडम्. पदच्छेद. येषाम् अर्थे काङ्क्षितं नः राज्यं भोगाः सुखानि च ते इमे अवस्थिताः युद्धे प्राणान् त्यक्त्वा धनानि च. सो काङ्क्षि नः एण्ड् राज्यं, देर् इस् अ विसर्ग सन्धि, उकारः एण्ड् देन् गुणः. देन् ते एण्ड् इमे, देर् इस् अ यान्तादेश सन्धि प्लस् यल् लोपः. देन् प्राणान् त्यक्त्वा, देर् इस् ए सन्धि. ऐ नो द सूत्र, ऐ डोण्ट् नो वाट्स् इस् काल्ड्. Nachavya Prashan is a sutra. Called Sattva Sandhi, commonly. So, I'm sorry, what is it called? Sattva. Sattva Sandhi. So it's not one Sandhi. So in multiple Sandhis. Multiple steps. Rules. But it is commonly referred to as Sattva Sandhi. Where Nakaraha Bhavati. So Tasya, you get Anuswara plus Sakara. अत्र सन्धिः काङ्क्षितं, देर् इस् ए अनुस्वार सन्धि, राज्यम् अनुस्वार सन्धि, विच् इस् इमे अवस्थिताः. इमे अवस्थिता, करेक्ट्. देर् इस् ए व्हाट् इस् राइट् हियर्, पूर्वरूपसन्धि. सम्यक्. इमे अवस्थिताः, इमे अवस्थिताः, पूर्वरूपसन्धि. अत्र विसर्गस्य लोपः. लोपः अवस्थिताः, करेक्ट्. ओके, ऐ डिण्ट् राइट् एनिथिङ्ग् फार् सामान्यार्थः. ऐ डिड् वाक्यविश्लेषणम्. इस् आर् ओके? ओके. सो ऐ स्टार्टेड् वित् भवति एण्ड् काङ्क्षितं. किं भवति? काङ्क्षितं भवति. किं काङ्क्षितं? भोगाः. पुनः किं काङ्क्षितं? सुखानि. वदतु, अहम् अनन्तरं वदामि. सो वदतु. किं काङ्क्षितं? नः राज्यं. देन् द सेकेण्ड् सेण्टेन्स् इस् अवस्थिताः सन्ति. के अवस्थिताः? ते इमे अवस्थिताः. कुत्र अवस्थिताः? युद्धे अवस्थिताः. किं कृत्वा अवस्थिताः? प्राणान् त्यक्त्वा अवस्थिताः. पुनः किं कृत्वा? धनानि त्यक्त्वा. तत्र किं कृत्वा? त्यक्त्वा. किं त्यक्त्वा? प्राणान्, धनानि च. एवमपि कर्तुं शक्यते. देन् ऐ वेण्ट् टु द व्याकरणांश. काङ्क्षितम् अकारान्त नपुंसकलिङ्ग काङ्क्षितशब्दाः द्वितीय एकवचनं. राज्यं अकारान्त नपुंसक राज्यशब्दाः प्रथमा एकवच प्रथमा That doesn't sound right. This should be dvitiya ekvachanam. Illa, illa. Ubhayam api prathama eva. Asma bhihi ishtam ityarthaha. So, kankshitam api prathama vibhakti. Karmani prayogaha. Ataha rajyam. Okay. Prathama vibhakti.
I wrote it as Prathama, but when I looked at it, it looked wrong. अत्र भोगाः इत्यत्र स्पष्टं ज्ञायते भोगाः संक्षितानि सो भोगाः अकारान्त पुल्लिङ्ग भोगशब्दः प्रथमा बहुवचनम् सुखानि अकारान्त नपुंसक सुखशब्दः प्रथमा बहुवचनम् ते दकारान्त पुल्लिङ्ग तत् शब्दः प्रथमा बहुवचनम् इमे मकारान्त पुल्लिङ्ग इदं शब्दः प्रथमा बहुवचनम् अवस्थिताः अकारान्त पुल्लिङ्ग अवस्थितशब्दाः प्रथमा बहुवचनम् प्राणान् अकारान्त पुल्लिङ्ग प्राणशब्दाः द्वितीया बहुवचनम् धनानि अकारान्त नपुंसकलिङ्ग धनशब्दाः द्वितीया बहुवचनम् येषां दकारान्त पुल्लिङ्ग यत् शब्दाः षष्टि बहुवचनम् नः दकारान्त पुल्लिङ्ग अस्मत् शब्दाः षष्टि बहुवचनम् त्रिलिङ्ग त्रिषु लिङ्गेषु समानः अस्मद् शब्दः अर्थे अकारान्त पुल्लिङ्ग अर्थशब्दाः सप्तमी एकवचनम् युद्धे अकारान्त नपुंसकलिङ्ग युद्धशब्दाः सप्तमी एकवचनम् त्यक्त्वा अव्ययं त्यज धातुः क्त्वा प्रत्ययः त्य च इस् अव्ययम् सम्यक् अन्वयरचना नः राज्यं भोगाः सुखानि च येषाम् अर्थे काङ्क्षितं भवति ते इमे प्राणान् धनानि च त्यक्त्वा युद्धे अवस्थिताः सन्ति सम्यक् उत्तमम् अत्र वाक्यद्वयं ये ते यच्छब्द तच्छब्दैः परस्परम् अन्वितं सो दे आर् कनेक्टेड् वित् द यत् अण्ड् तत् सो मुख्यं वाक्यमस्ति अवस्थिताः सन्ति अवस्थिताः सन्ति तिष्ठन्ति किं कृत्वा तिष्ठन्ति त्यक्त्वा विहाय किं विहाय प्राणान् जीवितं विहाय धनानि सम्पत् सम्पदं विहाय तिष्ठन्ति कुत्र अवस्थिताः सन्ति अथवा कुत्र तिष्ठन्ति युद्धे सङ्ग्रामे अवस्थिताः सन्ति के अवस्थिताः सन्ति ते इमे इट् इस् अ वेरि यूनीक् यूसेज् संस्कृते तदा तदा भवति स एषः त एते तच्छब्दस्य एतच्छब्दस्य तच्छब्दस्य इदं शब्दस्य एते इत्येव अर्थः पूर्वं येषां विषये अहम् उक्तवान् मम मातुलाः श्वशुराः पौत्राः इत्यादि सर्वं कथयति किल सो त इमे ते सर्वेपि स्वजनाः युद्धे सङ्ग्रामे जीवितम् ऐश्वर्यं सर्वमपि विहाय तिष्ठन्ति सो कीदृशाः ते इमे इति चेत् येषाम् अर्थे येषां बान्धवानां कृते एव काङ्क्षितम् अस्माभिः अभीप्सितम् सो डिज़ैर्ड् केषां काङ्क्षितं नः अस्माकं किं काङ्क्षितं राज्यं भूमिः भोगाः सुखानि भोगाः सुखानि वेरि सिमिलर् सो सुखानि सन्तोषः भोगाः वस्तूनि यैः सुखं प्राप्यते तानि वस्तूनि सो भोगाः सुखानि राज्यं च येषामर्थे नः काङ्क्षितं त इमे प्राणान् धनानि च त्यक्त्वा युद्धे अवस्थिताः तेषां कृते वयम् एतत् सर्वम् इच्छामः ते एव सर्वमपि त्यक्त्वा अत्र आगताः तर्हि अस्माभिः किमर्थं योद्धव्यम् इति तात्पर्यं व्याकरणांशाः उक्ताः अन्ये प्रश्नाः सन्ति वा ते त उभयं समानं वा इति अत्र सन्धिः अस्ति त इमे इत्यत्र सन्धिः अस्ति ते प्लस् इमे पूर्वमपि कुत्रापि दृष्टं भगवद्गीतायामेव अत्र आदौ ते इमे इति स्थिते आदौ यान्तवान्तादेशसन्धिः भवति यान्तवान्तादेशसन्धिः भवति चेत् तय् इमे यथा हरे ए हरये इति भवति
एवं ते इमे तयिमे इति भवति अनन्तरं यकारस्य लोपः भवति तदा त इमे ते इमे इत्येव तत्र शब्दः अन्ये केऽपि प्रश्नाः सन्ति वा यथा उक्तं प्राणान् त्यक्त्वा तत्रापि विशिष्टः सन्धिः अस्ति सत्त्वसन्धिः अन्ये केऽपि प्रश्नाः सन्ति वा काङ्क्षितम् इति क्तप्रत्ययान्तं नपुंसकलिङ्गं प्रथमाविभक्तिः एकवचनं सामान्यतः नपुंसकलिङ्गम् एकवचनं दत्तं राज्यं काङ्क्षितं भोगाः काङ्क्षिताः सुखानि काङ्क्षितानि इति अस्माभिः अन्वयकरणे भेदः कल्पनीयः सो सामान्यतः नपुंसकलिङ्गे एकवचनं दत्तं सो राज्यं काङ्क्षितं भोगाः काङ्क्षिताः सुखानि काङ्क्षितानि अन्ये प्रश्नाः सन्ति अग्रे गच्छामः एतान् नहन्तुम् इच्छामि घ्नतोऽपि मधुसूदन अपि त्रैलोक्यराज्यस्य हेतोः किन्नु महीकृते निर्मला राजशेखर अन्म्यूट् अन्ये महालक्ष्मी एतान् न हन्तुम् इच्छामि नतः अपि मधुसूदन अपि त्रैलोक्यराज्यस्य हेतोः किं नु महीकृते वाक्यविश्लेषणं क्रियापदम् इच्छामि सम्बोधनप्रथमाविभक्ति मधुसूदन नतः प्रथमाविभक्ति एतान् द्वितीयाविभक्तिः त्रैलोक्यराज्यस्य महीकृते हेतोः षष्ठी विभक्ति महीकृते मह्याः कृते महीकृते हेतोः केन् बि षष्ठी केन् बि पञ्चमी महीकृते वाट् कृते तदेव चिन्त्यमानमस्ति ओके अव्ययं हन्तुम् अपि न नु अन्वयः क्रियापदं न इच्छामि कः न इच्छामि अहम् अद्याः अर्जुनः किं कर्तुं न इच्छामि हन्तुं मारयितुं कस्य कृते हन्तुं न इच्छामि मही कृते भूम्याः कृते कस्य हेतोः त्रैलोक्यराज्यस्य त्रयाणां लोकानां कान् हन्तुम् एतान् इमान् रेणान् कीदृशः अहं नतः अपि प्रियः अन्वयः घ्नतः इत्यस्य कः अर्थः उक्तः नियः मृतः अथवा मारितः घ्नतः तात्पर्यः हे कृष्ण अहं येनान् हननं करणाय न स्पृहयामि म्रिये भवामि चेत् अपि अहम् एतान् मृतः भवामि चेदपि अहम् एतान् प्रहरणं कर्तुं न इच्छामि त्रयाणां लोकानाम् आधिपत्यं प्राप्येत् चेदपि अहं मारयितुं न इच्छामि एवं भूम्याः कृते कथं वा एतान् अहम् अन्तुम् इच्छेयम् ओके सम्यक् व्याकरणांशाः एतान्
अकारांत पुल्लिंग एतत् शब्दः द्वितीय विभक्ति बहुवचनम् हन्तुम् अव्ययम् तुमन् शब्द तुमन्नन्तम् इच्छामि इश् धातुः परस्मैपदी लट् लकार उत्तमपुरुष एकवचनम् नतः धातुः अहं न जानामि हन् धातुः धन् हन् हन् हन्ति ओके हन् धातुः कर्मणि प्रयोगं प्रथमाविभक्ति एकवचनं मधुसूदन अकारान्तपुल्लिङ्ग सम्बोधन प्रथमाविभक्ति एकवचनम् अपि अव्ययं त्रैलोक्यराज्यस्य अकारान्त नपुंसकलिङ्ग षष्ठी एकवचनं हेतोः उकारान्त पुल्लिङ्ग षष्ठी एकवचनं किं मकार अकारान्त किं शब्द मकारान्त किं शब्द प्रथमा एकवचनं नो अव्ययं मही ईकारान्त स्त्रीलिङ्ग पृथक् नो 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 महीकृते इति एकं पदम् इट्स् नाट् सेपरेट् वर्ड् महीकृते इति प्रायेण अव्ययं स्यात् कृते इति वदामः तस्य कृते एतस्य कृते सो कृते ऐ जस्ट् चेक् दिस् अप् किन्तु कृते इति अव्ययं स्यात् सो मह्याः कृते महीकृते इति एकं पदं सो भूनिमित्तम् इत्यर्थः सो महीकृते इति अव्ययम् इति चिन्तयामि यदि एतदस्ति सूचयामि अग्रिमवर्गे धन्यवादः सो मधुसूदन हे कृष्ण न इच्छामि न स्पृहयामि किं कर्तुं हन्तुं मारयितुं कान् हन्तुम् एतान् एतान् पुरतः स्थितान् स्वजनान् मारयितुं न इच्छामि कदा कीदृशः सन्नपि हन्तुं न इच्छामि घ्नतः अपि मारितः अपि यदि अहं तान् न मारयामि ते मां मारयेयुः किन्तु घ्नतः अपि मारितः सन् अपि एतान् मारयितुं न स्पृहयामि किं निमित्तं हन्तुं हेतोः कारणात् कस्य हेतु कस्मात् हेतोः त्रैलोक्यराज्यस्य हेतोः सो भुवनत्रयस्यापि आधिपत्यं लभ्यते चेदपि इत्यर्थः सो त्रैलोक्यराज्यस्य सो भुवनत्रयप्रभुत्वस्य कारणात् अपि इति वाक्यं समाप्यते किं नु महीकृते इत्युक्ते तत्रापि पूर्वं यथा किं नो राज्येन इति सो किम् इच्छामि इत्युक्ते न इच्छामि महीकृते नु सो महीकृते भूम्याः कारणेन केवलं भूलोकं प्राप्तुं किं नु इच्छामि इति अन्वयः न इच्छामि इत्येव उत्तरं सो महीकृते किं नु इच्छामि लोकत्रयस्यापि प्राप्तेः निमित्तं हन्तुं न इच्छामि महीकृते किं नु इच्छामि तत्र नु इति अव्ययं विशिष्य अर्थः न भावं सूचयति सो तावतः त्रैलोक्यराज्यस्य कारणात् न इच्छामि किं नु इत्युक्ते केवलम् इत्यर्थः तत्र भासते सो किं नु महीकृते केवलं भूम्याः कृते किम् इच्छामि न इच्छामि इत्यर्थः सो तत्र घ्नतः इत्यस्य कः अर्थः घ्नतः मारितः सो किल्ड् बै सम्बडि हन धातोः कर्मणि प्रयोगः घ्नतः मारितः किल्ड् इत्यर्थः सो हेतोः इति षष्ठी वा पञ्चमी वा उभयं स्वीकर्तुं शक्यते
हेतुशब्दस्य सर्वासु विभक्तिषु प्रयोगः भवति हेतुना हेतवे सो तेन कारणेन तस्मात् कारणात् तस्य कारणस्य तस्मिन् कारणे सर्वमपि अस्ति किन्तु सामान्यतः तृतीया अथवा पञ्चमी तेन कारणेन तस्मात् कारणात् सो तेन हेतुना तस्मात् हेतोः इति सामान्यतः तृतीया पञ्चमी उपयुज्यते षष्ठ्यामपि दोषः नास्ति अन्ये प्रश्नाः सन्ति वा व्याकरणांशाः ज्ञाताः सो महीकृते इत्यस्य विषये किञ्चित् दृष्ट्वा वदामि प्रायेण कृते इति अव्ययेन सह समासः स्यात् दृष्ट्वा वदामि हेतोः उकारान्तः पुल्लिङ्गः पञ्चमी अथवा षष्ठी एकवचनं घ्नतः अकारान्तः पुल्लिङ्गः प्रथमाविभक्तिः एकवचनं हन्तुं तुमुन्नन्तम् अव्ययम् अन्ये प्रश्नाः सन्ति वा अग्रिमपाठस्य कृते त्रयः श्लोकाः अनेन समाप्यते इत्युक्ते शिक्षायां भगवद्गीतायाः प्रथमाध्यायस्य सङ्ग्रहः सो प्रथमाध्यायस्य अन्तिमः श्लोकः एवमुक्त्वा अर्जुनस्सङ्ख्ये रथोपस्थ उपाविशत् विसृज्य सशरं चापं शोकसंविग्नमानसः सो एते त्रयः श्लोकाः सन्ति भगवद्गीतायाः तदग्रे कानिचन सुभाषितानि पश्यामः सो दीस् आर् द लास्ट् त्री श्लोकास् आफ् द भगवद्गीता डिस्क्रैब्ड् फार् शिक्षा भगवद्गीतायाः अन्तिमश्लोकाः इति न सो शिक्षा पाठ्यक्रमे अनेन भगवद्गीतायाः अध्ययनं समाप्यते अन्ये केऽपि सन्देहाः सन्ति वा अद्य कांश्चन लौकिकन्यायान् पश्यामः सो अ फ्यू न्यायास् सो न्यायः सामान्यतः ईडियम् इत्यादि अन्यासु भाषासु उच्यते सो कमपि अर्थं बोधयितुं स्वारस्य पूर्णं कथनं भवति उष्ट्रलगुडन्यायः इत्यस्ति कश्चित् उष्ट्रः भवति कुत्रापि दूरं गच्छामः तदा उष्ट्रस्य उपरि आरुह्य गच्छति तत्र लगुडः नाम एकं काष्ठं ताडयितुं काष्ठं यद्भवति सो अस्टिक् इस् काल्ड् लगुड सो सः लगुडः उष्ट्रस्य उपरि एव नीयते उष्ट्रः एव लगुडं वहति तेनैव लगुडेन स्वयं सः उष्ट्रः ताड्यते स्वतः उष्ट्रलगुडन्यायः सेल्फ् डिफीटिङ्ग् आर्ग्युमेण्ट् इति वदामः वयं किमपि कथयामः तदुपयुज्य अस्माकम् उपरि एव अन्ये आक्रमणं कुर्वन्ति चेत् उष्ट्रलगुडन्यायः इति उपयुज्यते सो अस्माभिः यत् कथ्यते तदेव उपयुज्य अस्माकमेव क्लेशः यदा भवति तदा एषः न्यायः भवति सो उष्ट्रः यथा लगुडं स्वयं वहति तेनैव ताड्यते एवं वयमेव किञ्चित् कृत्वा तस्य क्लेशं वयमेव अनुभवामः इत्यर्थः श्वश्रूनिर्गच्छोक्तिन्यायः इत्यस्ति एका कथा अस्ति किञ्चित् गृहं विद्यते कश्चन भिक्षुकः भिक्षां प्रार्थयमानः तत्र आगच्छति किमपि भवती भिक्षां देहि इति पृच्छति तदा गृहस्य स्नुषा श्वश्रूः स्नुषा मदर् इन् ला डाटर् इन् ला ज्ञायते सो स्नुषा आगच्छति सा वदति नास्ति किमपि न दीयते अग्रे गच्छतु इति प्रेषयति एतत् सा श्वश्रूः पश्यति दृष्ट्वा भिक्षुकं पुनः आनयति सः भिक्षुकः अग्रे गच्छति एषा आगच्छतु भवन्तम् एवं नास्ति इति वक्तुम् अस्याः कः कोऽपि अधिकारः नास्ति भिक्षुकः सन्तोषेण आगच्छति अस्तु किमपि लभ्यते वा इति किन्तु तदा श्वश्रूः कथयति किमपि नास्ति अहं वदामि अग्रे गच्छ इति अतः श्वश्रू निर्गच्छोक्तिः सो स्नुषया उक्तं निराकृत्य भिक्षुकं पुनराहूय सापि न ददाति
किन्तु मया उक्तं भवेत् इति सो पेट्टि बास् इति कथ्यते सर्वत्र सर्वेषाम् अनुभवे स्यात् स तत्र प्रसङ्गेन साधितं किमपि नास्ति किन्तु अधिकारस्य प्रतिष्ठापनमेव मदीयः अधिकारः निराकर्तुमपि ममैव अधिकारः इति यत्र व्यवहारः भवति तत्र अयं न्यायः उपयुज्यते पिष्टपेषणन्यायः बहुधा भवति पिष्टस्य पेषणं पेषणं कुट्टनं यदि किमपि धान्यं भवति तस्य चूर्णीकरणं पिश् पेषणम् इति उच्यते सो ग्रैंडिंग इंटु अ फ्लोर इज कॉल्ड पेषणं कस्य क्रियते पेषणं धान्यस्य पेषणं क्रियते तण्डुलः गोधूमः किञ्चित् धान्यमस्ति चेत् धान्यस्य पेषणं क्रियते किन्तु पूर्वमेव पिष्टमस्ति सो इट इज ऑलरेडी ग्राउंड इट इज ऑलरेडी फ्लोर सो तस्य पेषणं तेन किं सिद्ध्यति किमपि न सिद्ध्यति व्यर्थं कार्यं यत् पूर्वमेव साधितं तत्र पुनः पुनः वयं प्रयत्नं कुर्मः चेत् पिष्टपेषणं पिष्टस्यैव पुनः पेषणं प्रयोजनाय न भवति समाने अर्थे चर्वितचर्वणम् इत्यपि उच्यते चर्वणं सो चूयिङ्ग् सो भुक्तः आहारः तस्य चर्वणं क्रियते किन्तु चर्वितस्य पुनः पुनः चर्वणं किमर्थं प्रयोजनं नास्ति इति उभयमपि साधितस्य कार्यस्य पुनः पुनः करणं प्रयोजनं विना इत्यर्थे उपयुज्यते पिष्टपेषणं चर्वितचर्वणम् अन्धगजन्यायः एषः अपि प्रसिद्धः चत्वारः अन्धाः भवन्ति जन्मान्धाः गजः कथं भवति इति न जानन्ति कदाचित् गजः भवति तं स्पृष्ट्वा कश्चित् पादं स्पृशति ओहो गजः स्तम्भः इव अस्ति इति वदति अन्यः कश्चित् तस्य पुच्छं स्पृशति पुच्छं स्पृष्ट्वा ओ रज्जुः इव अस्ति गजः इति वदति अन्यः कश्चित् कर्णं स्पृशति कर्णं स्पृष्ट्वा गजः शूर्पः इव अस्ति इति वदति सो एतत् किमपि सम्पूर्णं ज्ञानं न पाक्षिकं ज्ञानं सो अन्धाः गजस्य विविधान् भागान् स्पृष्ट्वा भिन्नतया अवगच्छन्ति कस्यापि गजस्य सम्पूर्णं ज्ञानं न भवति सो कोऽपि अन्धः पूर्णं ज्ञानं न प्राप्तवान् केवलम् एकं मुखं दृष्ट्वा एकं भागं स्पृष्ट्वा तस्य ज्ञानमेव प्राप्तवान् सो एतदुच्यते काम्प्रहेन्सिव् पूर्णं ज्ञानं यद्भवति अथवा न्यारो वयं बहुधा समस्यानां विषये एतदुच्यते समस्यायाः सर्वाणि मुखानि ज्ञातव्यानि केवलम् एकया दृष्ट्या वयं पश्यामः चेत् पूर्णं ज्ञानं न भवति इत्यर्थः सो केनचिदत्र उच्यते पिष्टपेषणं सो किल्लिङ्ग् अ डेड् स्नेक् इति सत्यं स एव अर्थः यत् साधितं तत्र पुनः अरुन्धतीप्रदर्शनन्यायः सो तत् अरुन्धतीदर्शनं विवाह समये क्रियते अरुन्धती वस्तुतः बहु अत्यन्तं लघिष्ठं नक्षत्रं सो साक्षात् अरुन्धत्याः दर्शनं न भवति तत् सप्तर्षिमण्डले वसिष्ठनक्षत्रम् अस्ति वसिष्ठनक्षत्रस्य बहु समीपे भवति अरुन्धतीनक्षत्रं सो कथं प्रदर्श्यते आदौ वसिष्ठस्य नक्षत्रस्य प्रदर्शनं कृत्वा तस्य समीपे या अस्ति सा अरुन्धती इति सो विशिष्य पाठनवेलायां नोन् टु अन्नोन् यद् ज्ञायते आदौ सुलभतया अवगम्यते तस्य पाठनं कृत्वा ततः अज्ञातस्य पाठनं अथवा प्रदर्शनं करणीयं साक्षात् बहु क्लिष्टस्य पाठनं क्रियते चेत् अवगमनं क्लेशाय भवति तत्र अरुन्धतीप्रदर्शनन्यायः साक्षात् अरुन्धत्याः प्रदर्शनं न क्रियते अन्यत् ज्ञातम् अथवा सुलभतरम् आलम्ब्य अरुन्धत्याः प्रदर्शनं क्रियते इत्यर्थः
अन्तिमः गुड्डरिका प्रवाहन्यायः प्रसिद्धः शब्दः न गुड्डरिका इति बहु विरलः शब्दः मेषाणां यूथं फ्लाक् आफ् शीप् इत्यर्थः तद् ज्ञायते चेत् न्यायस्य अर्थः ज्ञायते यत्र एकः मेषः गर्ते पतति सर्वेपि मेषाः तमनुसृत्य गर्ते पतन्ति सो पृथक् चिन्तनं न भवति फ्लाक् मेण्टालिटि अथवा अन्धानुकरणम् इति यदुच्यते तदेव अनेन न्यायेन उच्यते सो एकः करोति गतानुगतिको लोकः न लोकः पारमार्थिकः एकः करोति इति कारणेन सर्वे कुर्वन्ति तत्र वस्तुतः किं प्रयोजनम् अथवा तेन किं सिद्ध्यति इति न चिन्तयन्ति इत्यर्थः अत्र अलं सो अद्य अनुनासिकसन्धिः ज्ञातः तस्य अभ्यासः अपि कृतः लौकिकन्यायाः केचन दृष्टाः अग्रिमवर्गे अग्रे पश्यामः अत्र स्थगयामः सो गुरुरेव गतिः गुरुमेव भजे गुरुणैव सहास्मि नमो गुरवे न गुरोः परमं शिशुरस्मि गुरोर्मतिरस्ति गुरौ मम पाहि गुरो प्रश्नाः सन्ति चेत् पृच्छन्तु राजेश्वरी राजेश्वरी अपि प्रश्नः अस्ति वा यु हेव् टु अन्म्यूट् युवर् सेल्फ् यु हेव् अ क्वश्चन् रामानुजन् नमस्ते क्वश्चन्स् आन् दि सेकेण्ड् श्लोक एषामर्थे काङ्क्षितं नः I was wondering for a while, how is it naha? You also, I mean, when you explained, you said asmabhihi, the tritiya vibhakti. Tritiya shakti ubhayam. Lokahitam mama karaniyam. Oh. Maya karaniyam mama karaniyam. Tritiya shakti ubhayam bhavati. Kridantana prayoga. Thank you. I vaguely remembered from the Kridanta class, but then I forgot. And then there's one other question. You said mama gets changed to mat. Is there a rule? Because I also see it in Bhagavad Gita, mat paraha, meaning Samasa mama paraha. Amam. Uttara pade parataha mama ityasya sthane mat iti adeshah bhavati. Mat griham, mat putraha, sarvatra bhavati. Okay. मम इत्यस्य स्थाने मत् इति आदेशः भवति षष्ठी समासे तत्पुरुषसमासे ओके ओके थैंक यू अस्तु तर्हि अत्र समापयामः अग्रिम सप्ताहे पश्यामः धन्यवादाः